दुर्गादेव्यै नमः। अथ कवचम। ओम नमश्चंडिकायै मार्कण्डेय उवाच। जद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां जन्य कश्चिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच। अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुक महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चण्डघण्टेति कुष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति कष्टं कात्यायनीति च सप्तमं कालरात्रि च महागौरीति चाष्टकं नवमं सिद्धात्री च नवदुर्गा प्रकीर्तिता। उक्तान्येतानि नामानि ब्रह्मणैव महात्मना। अग्निना दह्यमानस्तु शत्रुमध्ये गतो रणे विक्रमे दुर्गमे वापि बारजाता शरणं गता। न तेषां जायते किंचिदशुभं रणसंकटे नापदं तस्य पश्यामि शोक दुःख भयं नहि। जस्तु भक्त्या स्मृता नूनं तेषां सिद्धि प्रजायते। प्रेत संस्था तु चामुण्डा बाराही महिषासना ऐन्द्रिगत समारूढ़ा वैष्णवी गरुड़ासना माहेश्वरी वृखारूढ़ा कौमारी शिखवाहना ब्राह्मी हंस समारूढ़ा सर्वाभरण भूषिता लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेत रूप धरा देवी ईश्वरी वृखवाहना इत्येता मातरः सर्वा सर्वयोग समन्विता। श्रेष्ठैश्च मौक्तिकैः सर्वा दिव्यहार प्रलम्बिभिः इन्द्रनीलैर्महानीलैः पद्मरागैः सुशोभिते नानाभरण सौभाग्या नानारत्नोपशोभिता दृश्यन्ते रत्मारूढ़ा दिव्य क्रोध समाकुला। शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं च खड्गं च सार्गमायुधमुत्तमं कुलीशं च त्रिशूलं च पट्टिशं मुद्गरं तथा दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्त्यायुधा नित्यं देवानां तु हिताय वै। नमस्तेस्तु महारौद्रे महाघोर पराक्रमे महाबले महाकाये महाभय विनाशिनी त्राहि मां देवी दुष्प्रेक्षे शत्रूणां भयवर्धिनी। प्राच्यां रक्षतु मामेन्द्री अग्न्यामग्निदेविता जाम्यां रक्षतु बाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेत् वायव्यां मृगवाहिनी उदीच्यां पातु कौमारी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्राह्मी च मे रक्षेत् दस्ताद् वैष्णवी तथा एवं दश दिशो रक्षेत् चामुण्डा स वाहना। जया मे जागृतः पातु विजया पातु पृष्ठितः अजिता वाम पार्श्वे तु दक्षिणे चापराजिता शिखा मुद्योतिनी रक्षेदुमा मूर्धिनी व्यवस्थिता मालाधरी ललाटे तु भुवोर्मध्ये जशस्विनी त्रिनेत्रा च भुवोर्रक्षेद् यमघण्टा च नासिके शङ्खनी चाचकोर्मध्ये श्रोत्योर्द्वारवासिनी कपोलो कालिका रक्षेत् कर्णमूले तु शङ्करी नासिकायां सुगंधा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जीवायां तु सरस्वती दन्तान् रक्षतु कौमारी कण्ठमध्ये तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाख्या चिबुकं रक्षेत् वाचं मे सर्वमंगला ग्रीवायां भद्रकाली च पृष्ठदेशे धनुर्धरी नीलग्रीवा बहिकण्ठे नलिकां नलकूबरी खड्गधारिण्यो स्कन्दौ बाहु मे वज्रधारिणी हस्त्योर्दण्डिनी रक्षेत् दम्भिका चाङ्गुलीषु च नखाञ्चुलेश्वरी रक्षेत् कुच्छौ रक्षेन्लेश्वरी स्तनौ रक्षेन्महादेवी मनः शोक विनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिका मेढे गुदे महिक वाहिनी कट्यां भगवती रक्षेत् जानुनी विंध्यवासिनी जंगे महाबला रक्षेत् सर्वकाम प्रदायिनी गुल्प्योर्नारसिंही च पादपृष्ठे च तेजसी पदांगुली श्रीधरी रचेत् पादाधस्थलवासिनी नकान्दंष्टा कराली च कैशांश्चैवोर्धकेशिनी रोमकूपेषु कौमारी त्वचं वागीश्वरी तथा रक्तमज्जावशा मांसान्यंसमेधांसि पार्वती अन्त्राणि कालरात्रि च पितं च मुक्तेश्वरी पद्मावती पद्मकोशे कपे चूड़ामणिस्तथा ज्वालामुखी नखज्वालां विद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरी तथा अहंकार मनोबुद्धिं रक्षेन्मे धर्मधारिणी प्राणापानौ तथा व्यानं उदानं च समानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणदायिनी रसे रूपे च गन्धे च शब्दे स्पर्शे च जोगिनी सत्यं रजस्तमश्चैव रक्षेन्नारायणी सदा आयु रक्षत वाराही धर्मं रक्षत वैष्णवी। जशः कीर्तिं च लक्ष्मीं च सदा रक्षन्तु मातरः। गोत्रमिन्द्राणि मे रक्षेत् पशून् रक्षतु चण्डिका पुत्रान् रक्षेन् महालक्ष्मीं भार्यां रक्षतु भैरवी। धनं धनेश्वरी रक्षेत् कौमारी कन्यकस्तथा पंथानं सुप्ता रक्षेन् मार्गं क्षेमं करी तथा राजद्वारे महालक्ष्मी विजयाः सर्वतः स्थिता रक्षेन्मे सर्वगात्राणि दुर्गा दुर्गापहारिणी रक्षाहीनस्त्वजस्थानं वर्जितं कवचेन च सर्वं रक्षत मे देवी जयन्ती पापनाशिनी। पदमेकं न गच्छेतु यदिच्छेतु महात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्तत्रार्थलाभश्च विजयः सर्वकामिकः। जम जम चिन्तयते कामं तं तं प्राप्नोति मानवः परमैश्वर्यमतलं प्राप्नोति विकलः पुमान्। निर्भयो जायते मर्त्यः संग्रामे कुपराजितः ते लोके भवेत् पूज्यः कवचेनावृतः पुमान्। इदं तु देव्याः कवचं देवानामपि दुर्लभं जो इदं कवचं धृत्वा संग्रामं प्रविशन्नरः जित्वा च शौरिपून् सर्वान् कल्याणे गृहमाप्नुयात्। जाप्टेत्प्येतो नित्यं त्रिसन्ध्यं सद्वान्वितः दैवी कला भवेत् तस्य त्रैलोक्ये चापराजितः। जीवेद् वर्षशतं साङ्गमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लुता विस्फोटकादयः स्थावरं जङ्गमं चापि कृत्रिमं चापि अविचारिणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराखेस्त्राश्चैव सर्वजाश्चोपि देशिका सहजा कुलजा माला डाकिनी शाकिनीति च अन्तरिक्षचरा घोरा डाकिन्यश्च महाबला ग्रहभूत पिशाचाश्च जक्ष गन्धर्व राक्षसा ब्रह्मराक्षस वेताला कुष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे संस्थे मानोन्नतिर्भवेद्यागः तेजो वृद्धि परा भवेत्। जस्सा वर्धते सोऽपि कीर्तमण्डित भूतले तस्मात् जपेत् सदा भक्त्या कवचं कामदं मुने। जपेत् सप्ततिं चण्डीं कृत्वा कवचमग्रतः अभिघ्नेन भवेत् सिद्धि चण्डी जप समुद्भवा। यावद् भूमण्डलं दत्ते सौशैलवनकाननं तावत् तिष्ठति मेदिन्यां सन्तते पुत्रपौत्रिके। देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादता। इति बारा पुराणे हरिहर ब्रह्म कृतं श्रीदेव्या कवचं संपूर्णं। श्री दुर्गार्पणमस्तु। श्री दुर्गार्पणमस्तु। श्री दुर्गार्पणमस्तु।